अथ 3अधिकशततमः सर्गः। ताम् श्रुत्वा करुणाम् वाचम् पितुर्मरणसंहिताम् राघवो भरतेनोक्ताम् बभूव गतचेतनः। तम् तु वज्रमिवोत्सृष्टमाह वेदानवारिणा वाग्वज्रम् भरतेनोक्तममनोज्ञम् परन्तपः। प्रगृह्य रामो बाहू वै पुष्पिताङ्ग इव द्रुमः वने परशुना कृत्तस्तथा भुवि पपातः। तथा हि पतितम् रामम् जगत्याम् जगतीपतिम् कूलघातपरिश्रान्तम् प्रसुप्तमिव कुञ्जरम्। भ्रातरस्ते महेश्वासम् सर्वतः शोककर्षितम् रुदन्तः सह वैदेह्या शिशिचुः सलिलेन वै। स तु संज्ञाम् पुनर्लब्ध्वा नेत्राभ्यामश्रुमुत्सृजन् उपाक्रामद काकुत्स्थः कृपणम् बहुभाषितुम्। स रामः स्वर्गतम् श्रुत्वा पितरम् पृथिवीपतिम् उवाच भरतम् वाक्यम् धर्मात्मा धर्मसंहितम्। किम् करिष्याम्ययोध्यायाम् ताते दिष्टाम् गतिम् गते कस्ताम् राजवराद्धीनामयोध्याम् पालयिष्यति। किम् नु तस्य मया कार्यम् दुर्जातेन महात्मनः यो मृतो मम शोकेन समया न च संस्कृतः। अहो भरतसिद्धार्थो येन राजा त्वया नघा शत्रुघ्नेन च सर्वेषु प्रेतकृत्येषु सत्कृतः। निष्प्रधानामनेकाग्राम् नरेन्द्रेण विना कृता निवृत्तवनवासोऽपि नायोध्याम् गन्तुमुत्सहे। समाप्तवनवासम् मामयोध्यायाम् परन्तप को नु शासिष्यति पुनस्ताते लोकान्तरम् गते। पुरा प्रेक्ष्य सुवृत्तम् माम् पिता यान्याह सान्त्वयन् वाक्यानि तानि श्रोष्यामि कुतः कर्णसुखान्यहम्। एवमुक्त्वाथ भरतम् भार्यामभ्येत्य राघवः उवाच शोकसन्तप्तः पूर्णचन्द्रनिभानना सीते मृतस्ते श्वशुरः पितृहीनोऽसि लक्ष्मण। भरतो दुःखमाचष्टे स्वर्गतिम् पृथिवीपतेः ततो बहुगुणम् तेषाम् बाष्पम् नेत्रेष्वजायत। तथा ब्रुवति काकुत्स्थे कुमाराणाम् यशस्विनाम् ततस्ते भ्रातरः सर्वे भृशमाश्वास्य दुःखितम् अब्रुवम् जगति भर्तुः क्रियतामुदकम् पितुः। सा सीता स्वर्गतम् श्रुत्वा श्वशुरम् तम् महानृपम् नेत्राभ्यामश्रुपूर्णाभ्याम् न शशाकेक्षितुम् प्रियम्। सान्त्वयित्वा तु ताम् रामो रुदतीम् जनकात्मजाम् उवाच लक्ष्मणम् तत्र दुःखितो दुःखितम् वचः आनयेऽङ्गुदिपिण्याकम् चीरमाहरचोत्तरम् जलक्रियार्थम् तातस्य गमिष्यामि महात्मनः। सीता पुरस्ताद्व्रजतु त्वमेनामभितो व्रज अहम् पश्चाद्गमिष्यामि गतिर्ह्येषा सुदारुणा। ततो नित्यानुगस्तेषाम् विदितात्मा महामतिः मृदुर्दान्तश्च कान्तश्च रामे च दृढभक्तिमान् सुमन्त्रस्तैर्नृपसुतैः सार्धमाश्वास्य राघवम् अवतारयदालम्ब्य नदीम् मन्दाकिनीम् शिवा। ते सुतीर्थाम् ततः कृच्छ्रादुपगम्य यशस्विनः नदीम् मन्दाकिनीम् रम्याम् सदा पुष्पितकाननाम् शीघ्रस्रोतसमासाद्य तीर्थम् शिवमकर्दमम् शिशिचुस्तूदकम् राज्ञे तत एतद्भवत्विति प्रगृह्यतु महीपालो जलापूरितमञ्जलिम् दिशम् याम्यामभिमुखो रुदन् वचनमब्रवीत् एतत्ते राजशार्दूलविमलम् तोयमक्षयम् पितृलोकगतस्याद्यमद्दत्तमुपतिष्ठतु। ततो मन्दाकिनीतीरम् प्रत्युत्तीर्य स राघवः पितुश्चकार तेजस्वी निर्वापम् भ्रातृभिः सह ऐङ्गुलम्बदरैर्मिश्रम् पिण्याकम् दर्भसंस्तरे
न्यस्य रामः सुदुःखार्तो रुदन्वचनमब्रवीत् इदम् भुङ्क्ष्व महाराज प्रीतो यदशनावयम् यदन्नः पुरुषो भवति तदन्नास्तस्य देवताः ततस्तेनैव मार्गेण प्रत्युत्तीर्य सरित्तटात् आरुरोहनरव्याघ्रो रम्यसानुम् महीधरम् ततः पर्णकुटीद्वारमासाद्य जगतीपतिः परिजग्राह पाणिभ्यामुभौ भरतलक्ष्मणौ तेषाम् तु रुदताम् शब्दात् प्रतिशब्दो भवद्गिरौ भ्रातॄणाम् सह वैदेह्या सिंहानाम् नर्दतामिव महाबलानाम् रुदताम् कुर्वतामुदकम् पितुः विज्ञाय तुमुलम् शब्दम् त्रस्ता भरतसैनिकाः अब्रुवंश्चापि रामेण भरतः सङ्गतो ध्रुवम् तेषामेव महान् शब्दः शोचताम् पितरम् मृतम् अथवाहान् परित्यज्य तम् सर्वेऽभिमुखास्वनम् अप्येकमनसो जग्मुर्यथा स्थानम् प्रधाविताः हयैरन्ये गजैरन्ये रथैरन्ये स्वलङ्कृतैः सुकुमारास्तथैवान्ये पद्भिरेव नराययुः अचिरप्रोषितम् रामम् चिरविप्रोषितम् यथा द्रष्टुकामो जनः सर्वो जगाम सहसाश्रमम् भ्रातॄणाम् त्वरितास्ते तु द्रष्टुकामाः समागमम् ययुर्बहुविधैर्यानैः खुरनेमि समाकुलैः सा भूमिर्बहुभिर्यानैरथनेमि समाहता मुमोच तुमुलम् शब्दम् द्यौरिवाभ्रसमागमे तेन वित्रासिता नागाः करेणुपरिवारिताः आवासयन्तो गन्धेन जग्मुरन्यद्वनम् ततः वराहवृकसिंहाश्च महिषासृमरास्तथा व्याघ्रगोकर्णगवया वित्रे स्वःपृषतैः सह रथाह्वहंसा नत्यूहाः प्लवाः कारण्डवाः परे तथा पुंस्कोकिलाः क्रौञ्चा विसञ्ज्ञाभेजिरे दिशः तेन शब्देन वित्रस्तैराकाशम् पक्षिभिर्वृतम् मनुष्यैरावृता भूमिरुभयम् प्रबभौ तदा ततस्तम् पुरुषव्याघ्रम् यशस्विनमकल्मषम् आसीनम् स्खण्डिले रामम् ददर्श सहसा जनः विगर्हमाणः कैकेयीम् मन्थरासहितामपि अभिगम्य जनो रामम् बाष्पपूर्णमुखोऽभवत् तान्नरान् बाष्पपूर्णाक्षान् समीक्ष्याथ सुदुःखितान् पर्यश्वजत धर्मज्ञः पितृवन्मातृवच्चसः स तत्र कांश्चित्परिषस्वजेन नराश्च केचित्तु तमभ्यवादयन् चकार सर्वान् स वयस्य बान्धवान् यथार्हमासाद्य तदा नृपात्मजः ततः स तेषाम् रुदताम् महात्मनाम् भुवम् चखम् चानुविनादयन् स्वनः गुहागिरीणाम् च दिशश्च सन्ततम् मृदङ्गघोषप्रतिमो विशुश्रुवे इत्यार्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये अयोध्याकाण्डे 3अधिकशततमः सर्गः।